नमस्ते भगिनी। नमस्ते भगिनी। ओम श्री गुरुभ्यो नमः। ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ विंशतितमं दशकम् ऋषभयोगीश्वरचरितवर्णनम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजादुतितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्ये हमिति ब्रुवाणः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूर्वृषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकीभृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेनद् व्यदधाः सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरता शयोऽपि अजीजनस्तत्र शतन्तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्र मध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपम् दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरुवात नाथ नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। उत्तमं भगिनी। I didn't find any mistakes. धन्यवादः। नमस्ते भगिनी। नमस्ते भगिनी। I'll start. Oh yes भगिनी, sorry, yes. अत विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजा दुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये
तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामतमेरुदेव्यां त्वमंशतो भूर्ऋषभाभिधानः आलोकसामान्यगुणप्रभाव प्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारम् निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन् निषेवी गतः किलानन्द पदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन् न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षम् जितेन्द्रदत्तां कमनी जयन्तीम् अतोद्वहन्नात् मरताशयोऽपि अजीजनस्तत्र शतन्तनूजा येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचर्या परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नाम् महीमहीनात्मरसाभिलीनः शयोव्रतं गोमृगकाकचर्यां चिरञ्चरन्नाप्य परं स्वरूपम् दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरुवातनाथ नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते उत्तमं भगिनी. I didn't find anything. धन्यवादः भगिनी धन्यवादः भगिनी धन्यवादः. नमस्ते भगिनी. अथ 20तमं दशकं ऋषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुत्वस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथर्मेरुदेव्यां त्वमंशतो भूर्ऋषभाभिधानः अलोकसामान्यगुणप्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या
तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुष्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन दधास्सु वर्षम् जितेन्द्रदत्तान् कमनीञ्जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनत्तत्र शतन्तनूजान् येषान् क्षितीशो भरतोऽग्रजन्मा नवा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्यवृत्तिम् अथा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नाम् महीमहीनात्मरसाभिलीनः शयुव्रतन् गोमृगकाकचर्याम् चिरञ्चरन्नाप्यपरं स्वरूपम् दवाहृताङ्गः कुटकाचले त्वम् तापान् ममापाकुरुवात नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते Uttamam Bhagini. Fifth sloka, fourth. I know you did it afterwards. Just for fluency, can you repeat one time? Fifth sloka, fourth line. स्ववर्षमेन द्वदधासु वर्षम् One more time, sorry, Bhagini. स्ववर्षमेनाद्व्यदधासु Swavarusha menat vyadadhasu varusham. स्ववर्षमेनाद्व्यदधासु. One more time. Sorry, start from the beginning. स्ववर्षमेनाद्वदधासु वर्षम्. Something you are saying different, Bhagini. Swavarusha menat vyadadhasu varusham. मेनाद्व्यदधासु वर्षम्. Correct? Okay. स्ववर्षमेनाद्व्यदधासु वर्षम्. Menat solading. You don't say that. Menat. Swavarusha menat vyadadhasu varusham. Menat, if you are making it a dirgha, then it is come. Swavarusha menat vyadadhasu varusham. स्ववर्षमेनाद्व्यदधासु वर्षम्. Very good. I think just for clarification, 9th second pada. 9th second line. Bhavan kurvan bhavan sarva. First, in the flow, Guruvan something I heard it. Kurvan. Yeah, that's what I heard it wrong. Also, it's a reason. Dhanyawad Bhagini. Namaste Bhagini. Namaste Bhagini. Atta vimshatitamam dashakam Rishabhayogishwara Charita Varnanam Priyabratasya Priyaputra Bhutad Agnidra Raja Tudito Hinabhihi Tvandrishtavanishtadamishti Madhye Tavaiva Tushti Kritayajna Karma Abhishtutas-tatra Munishwaraistvam Rajñasvatulyam Sutamadhyamanaha Swayanjanishyeham-iti bruvanaha Tirodadha barhishi Vishwamurte Nabhi
नाभिप्रियायामथ मेरुदेव्यां त्वमं शतो भूरिषभाभिधानः अलोकसामान्यगुणप्रभाविताशेष जनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवे गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्ष कृदादमर्षात् ववर्षनास्मिन् जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अतो त्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरदोक्तजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतन् गोमृगकाकचर्यां चिरन् चरन्नाप्यपरं स्वरूपं दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुर्वातनाथ नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते. Very good, Kutam Bhagini. Third sloka, can you say it completely one more time, Bhagini? I didn't hear it properly. नाभिप्रियायामथ मेरुदेव्यां त्वमं शतो भूर्ऋषभाभिधानः अलोकसामान्यगुणप्रभाविताशेष जनप्रमोदः. Very good, Bhagini. Yeah, you missed that Vittam. I didn't hear it properly last time. You did it this time correct. Sixth sloka, second pada. अत्तोत्वहन्नात्मरताशयोऽपि. Last time dasa, this time tasa. Tasha yopi. Dasa, even the flow it came out as a dasa first time. Now it is tasa. Uttamam Bhagini. Thank you, Bhagini. Done.